परित्राण पूजेस प्रारंभ होत आहे। आपण सर्वांनी हृदयाशी हात जोडून या अमृततुल्य बुद्धवाणीला आपल्या हित सुखाकरिता भिक्खू संघाकडून श्रवण करणार आहात, ग्रहण करणार आहात, तेव्हा हृदयाशी हात जोडावेत। शांत, एकाग्र आणि श्रद्धायुक्त चित्ताद्वारे परित्राणाला ऐकावे। सर्वांनी 3 वेळा साधुकार द्यावा। साधु साधु साधु। नमो तस् भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस् भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस् भगवतो अरहतो सम्मा सम्बुद्धस्स। ये संता संतचित्ता ते शरणा शरणा ये लोकंतरे वा भूम्मा भूम्माच देवा। गुणगण गहना व्यावटा सब कालं ये ते आयन्तु देवा। वर कनकमये मेरुराजे वसन्तो संतो संतो सहेतु मुनिवर वचनं सोतुमग्गं समग्गा। सभ्येषु चक्रवालेषु यक्षा देवाच ब्रह्मणो। यं अम्मेहि कतं पुण्यं सब्बसम्पत्तिसाधकं। सभ्ये तं अनुमोदित्वा समग्गा शासने रता। प्रमादरहिता भुन्तु आरक्षासु विशेषतो। शासनस्य च लोकस्य उढ्ढि भवतु सर्वदा। शासनमपि च लोकं च देवा रक्षन्तु सर्वदा। सद्धिं हन्तु सुखी सभ्ये परिवारे हि यत्तनो। अनिघा सुमना हन्तु सह सभ्ये हि ज्ञातिभिः। राजतु वा चोरतु वा मनुष्यतु वा मनुष्यतु वा। अज्ञिकतु वा उदकतु वा पिशाचतु वा खानुकतु वा। कंठकतु वा नखतु वा जनपदरुगतु वा। असद्धम्मतु वा असन्दिठितु वा अस्सपुरिसतु वा। चण्डहत्थि अस्समीग गोन कुकुर अहिविच्छिका। मणि सप्प दीपि अक्षतरक्ष सुकर महिष यक्ष रक्षसादिः। नाना भयतो वा नाना रोगतो वा नाना उपद्रवतो वा सभ्ये आरक्षं गणन्तु। एतेन सच्चवज्रेन शोथिते हन्तु सर्वदा। एतेन सच्चवज्रेन सर्वदुःख सर्वभय सर्वरोग विनश्यतु। एतेन सच्चवज्रेन होतु ते जयमङ्गलं ते। साधु। इति पिसो भगवा अरहं सम्मा सम्बुद्धो विद्याचरण संपन्नो। सुगतो लोकविदु अनुत्तरो। पुरुषधम्म सारथि सत्था देव मनुष्यानं बुद्धो भगवाति। बुद्धं जीवितपर्यन्तं शरणं गच्छामि। ये च बुद्धा अतीता च ये च बुद्धा अनागता। पच्चुपन्ना च ये बुद्धा अहं वन्दामि सर्वदा। स्वाख्यातो भगवता धम्मो सन्दिट्ठिको अकालिको। यहि पस्सिको औपनायिको पच्यतं वेदितव्यो विनियोहिति। धम्मं जीवितपर्यन्तं शरणं गच्छामि। ये च धम्मा अतीता च ये च धम्मा अनागता।
पच्चुपन्ना च ये धम्मा अहं वन्दामि सर्वदा सुपटिपन्नो भगवतो सावक संघो उजुपटिपन्नो भगवतो सावक संघो न्यायपटिपन्नो भगवतो सावक संघो सामीचिपटिपन्नो भगवतो सावक संघो यदिदं चत्तारि पुरुषयुगानि अट्ठपुरुषपुगला एष भगवतो सावक संघो आहुनेयो पाहुनेयो दक्षिणेयो अंजलिकरणयो अनुत्तरं पुण्यं खेतं लोकस्याति संघं जीवितपर्यन्तं शरणं गच्छामि ये च संघा अतीता च ये च संघा अनागता पच्चुपन्ना च ये संघा अहं वन्दामि सर्वदा वन्दामि चेति यं सर्वं सर्वठानेषु प्रतिष्ठितं शारीरिकधातु महाबोधि बुद्धरूपं सकलं सदा यस्य मूल्ये निसिन्नो वसब्बारि विजयं अक्का पत्तो सब्बन्युतं सत्था वन्दे तं बोधिपादपं इमे ते महाबोधि लोकनाथेन पूजिता अहं पीते नमस्सामि बोधिराजानमत्तुते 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 इमाय धम्मानुधम्मपटिपत्तिया बुद्धं पूजयामि इमाय धम्मानुधम्मपटिपत्तिया धम्मं पूजयामि इमाय धम्मानुधम्मपटिपत्तिया संघं पूजयामि अद्धा इमाय पटिपत्तिया जाति जरा मरणं महापरिमुञ्चसामि इमिना पुण्यकम्मेन मामे बालसमागमो सत्तं समागमो हन्तु यावनिब्बानपत्तिया देवो वसतु कालेन सस्य सम्पत्ति हेतु च हितो भवतु लोको च राजा भवतु धम्मिको इमाय बुद्ध पूजाय कत्ताय शुद्धचेतसा चिरं तिष्ठं तु सद्धम्मो लोको हन्तु सुखी सदा इमाय धम्म पूजाय कत्ताय शुद्धचेतसा चिरं तिष्ठं तु सद्धम्मो लोको हन्तु सुखी सदा इमाय संघपूजाय कत्ताय शुद्धचेतसा चिरं तिष्ठं तु सद्धम्मो लोको हन्तु सुखी सदा एतेन सच्चवज्रेन शोथिते हन्तु सर्वदा एतेन सच्चवज्रेन सर्वदुःख सर्वभय सर्वरोग विनश्यतु एतेन सच्चवज्रेन होतु ते जयमङ्गलं ते पानिधानतो पट्ठाय तथागतस्य 10 पारमियो 10 उपपारमियो 10 परमत्थ पारमियोति समन्तिंस पारमियो 5 महापरिच्चागे लोकत्थचर्यं ज्ञातत्थचर्यं बुद्धत्थचर्यन्ति तिस्सोचर्यायो पश्चिम भवे गब्भ उक्कन्ति जातिं अभिनिक्खमनं प्रधानचर्यं बोधिपलक्के मारविजयं सब्बन्युत्त ज्ञानपटिवेदं धम्मचक्कपवत्तनं नवलोकुत्तरधम्मेति सब्बेऽपि मे बुद्धगुणे अवज्यत्वा वेशालियातिषु पाकारान्तरेषु तियामरन्ति परितं करन्तो आयस्मा आनन्दथेरो वियकारुण्यचित्तं उपट्ठपेत्वा कोटिशतसहस्रेषु चक्रवालेषु देवता
यस्सानं पटिगह्नन्ति यञ्च वेशालियापुरे रोगा मनुष्यदुर्भिक्ख सम्भुतं त्रिविधं भयं क्षिप्पमन्तर्धापेसि परितं तं भनामहे यानि दभूतानि समागतानि भूमानि वायानि व अन्तरिक्षे सब्बेव भूता सुमना भवन्तु अथोऽपि सकञ्च शृण्वन्तु भासितं तस्मा हि भूतानि समेत सब्बे मेतं करोथ मानुषीयापजाय दिवाचरतो च हरन्ति ये बलिं तस्मा हि निरक्षत अपमत्ता यं किञ्चिवित्तं इधवाहुरं वा सज्ञेषु वायं रतनं पनीतं ननो समङ्गद्धि तथागतेन इदंपि बुद्धेरतनं पनीतं एतेन सच्चेन सुवद्धि होतु खयं विरागं अमतं पनीतं यदज्जगा शक्यमुनि समाहितो न तेन धम्मेन समद्धि किंचि इदंपि धम्मे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु यं बुद्धसिद्धो परिवन्नै शुचिं समाधिमानन्तरिकन्यमाहु समाधिना तेन समो न विज्जति इदंपि धम्मे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु ये पुग्गला 864 एतानि युगानि होन्ति ते दक्षिणेया सुगतस्य सावका एतेषु दिनानि महफलानि इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु ये सुपयुक्ता मनसा दल्लेन निक्कामिनो गोतमशासनम्मि ते पत्तिपत्ता अमतं विगह्य लब्धा मुधा निभृतिं भुञ्जमाना इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु यथिन्दखिल्लो पठविस्सितोऽसिया चतुर्भिवाते हि असम्पकम्पियो तथोपमं सत्पुरुषं वदामि यो अर्यसच्चानि अवेच्च पश्यति इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु ये अर्यसच्चानि विभावयन्ति गम्भीरपन्नेन सुदेशितानि किंचापि ते होन्ति भूसंपमत्ता न ते भवं अट्ठमं मादयन्ति इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु सहावत्सदस्सन संपदाय तयस्सु धम्मा जहिता भवन्ति सक्काय दिट्ठि विचिकित्सितं च शीलबतं वापि यदद्धि किंचि चतुःपाये हि च विप्रमुक्तो छछाभिठानानि अभव्वकन्तो इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु किंचापि शोकं करोति पापकं कायेन वाचा उदचेतसा वा अभव्वसो तस्य पटिच्छदाय अभव्वता दिट्ठपदस्य उत्ता इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु वनप्पगुम्बे यथा पुष्सितज्ञे गिम्मानमासे पटमस्मिन् गिम्मे तथोपमं धम्मवरं अदेशयि निब्बानगामि परमं हिताय इदंपि बुद्धे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु वरो वरन्यो वरदो वराहरो अनुत्तरो धम्मवरं अदेशयि इदंपि बुद्धे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु क्षीणं पुराणं नवं नत्थि संभवं विरक्तचित्तायति के भवस्मिन् ते क्षीणबीजा अविरुल्लिछन्दा निब्बन्ति धीरा यथायं प्रदीपो इदंपि संघे रतनं पनीतं एतेन सच्चेन सुवद्धि होतु
यानि भूतानि समागतानि भूमानि वायानि व अन्तरिक्षे तथागतं देवमनुष्यपूजितं बुद्धं नमस्साम सुवति होतु। यानि भूतानि समागतानि भूमानि वायानि व अन्तरिक्षे तथागतं देवमनुष्यपूजितं धम्मं नमस्साम सुवति होतु। यानि भूतानि समागतानि भूमानि वायानि व अन्तरिक्षे तथागतं देवमनुष्यपूजितं संघं नमस्साम सुवति होन्तु। एतेन सच्चवज्रेन शोथिते होन्तु सर्वदा। एतेन सच्चवज्रेन सर्वदुःख सर्वभय सर्वरोग विनश्यतु। एतेन सच्चवज्रेन होतु ते जयमङ्गलं ते। यस्यानुभावतो यक्खानेव दस्यन्ति भिस्सनं यम्मी चेवानुयुज्यन्तो रत्तिन्दीव मतन्दितो सुखं सुपति सुतो च पापं किञ्चिन पश्यति एवमादिगुणोपेतं परितं तं भनामहे करणीयमत्थ कुशलेन यन्तं सन्तं पदं अभिसमेच्छ सक्को उजु च सुजु च सुवचो च समुदु अनतिमानि संतुष्को च शुभरो च अपकिच्चो च सल्लहु कौति संतीन्द्रियो च निपको च अपगभ्भो कुलेषु अनुनुगिद्धो न चंखुदं समाचरे किंचि ये नवीन्यो परे उपवदेयो सुखिनो वाखेमिनो हन्तु सब्बे सत्ता भवन्तु सुखितत्ता ये केचिपान भूतत्थि तसा वा धावरा व अनवशेषा दीघा वा एव महन्ता मध्यमा रसका अनुकत्तुला दिट्ठा वा एव अदिट्ठा एतदूरे वसन्ति अविदूरे भूता वा संभवेशी वा सब्बे सत्ता भवन्तु सुखितत्ता न परो परं निकुब्बेथ नाथि मन्येथ कथचिनं कंचि व्यारोसना पटिगसंज्ञा नायमय्य स दुःखमिच्छय्य माता यथा नियं पुत्रं मायुषा एकपुत्रं मनुरक्षे एवंपि सर्वभूतेषु मानसं भावय अपरिमाणं मेतञ्च सर्वलोकस्मिन् मानसं भावय अपरिमाणं ऊर्ध्वं अधो च तिर्यं च असंबाधं अवेरं मसपत्तं तिष्ठं चरं निसिन्नो वा शयानो वा यावतस्य विगतमिद्धो एतं सतिं अदिठेय ब्रह्ममेतं विहारं मिदमाहु दिठ्ठिं च अनुपगम्यशीलवात् संपन्नो कामेषु विनयगेधं नहि जातु गभ्भसेयं पुनरेतिति एतेन सच्चवज्रेन शोथिते होन्तु सर्वदा एतेन सच्चवज्रेन सर्वदुःख सर्वभय सर्वरोग विनश्यतु एतेन सच्चवज्रेन होतु ते जयमङ्गलं ते। अपस्सने हि नाथस्य शासने साधु सम्मते अमनुष्ये हि चण्डे हि सदा किब्बिसकारिभिः परिसानं च तत्सनं अहिंसाय च गुत्तिया यं देशेसि महावीरो परितं तं भनामहे विपश्चित्सच्चनमत्थु चक्षुमन्तस्य श्रीमतो शिखिसापि चनमत्थु सर्वभूतानुकम्पिनो वेशभूषच्चनमत्थु नाथकस्य तपस्विनो नमत्थु कक्कुसन्धस्य मारसेनापमद्दिनो
कोनागमनस्स नमत्तु वामनस्स उसीमतो कस्सपस्सच्च नमत्तु विप्पमुत्तस्स सब्बदी अंगीरस्सस्स नमत्तु सख्यपुत्तस्स श्रीमतो यो इमं धम्मं देशेसि सब्बदुःखापनुदनं ये चापि निब्बुता लोके यथा भूतं विपश्यिषुं ते जना अपि सुनाथ महन्ता वितसारदा हितं देवमनुसानं यं नमस्सन्ति गोतमं विद्याचरणसम्पन्नं महन्तं वितसारदं एते चञ्चेत सम्बुद्धा अनेकशतकोटियो सब्बे बुद्धा समसमा सब्बे बुद्धा महिद्धिका सब्बे दशबलुपेता वे सारञ्जेहुपागता सब्बे ते पटिजानन्ति असबन्ठानमुत्तमं सिंहनादं नदन्ते ते परिसासु विशारदा ब्रह्मचक्रं पवत्यन्ति लोके अपटिवत्यं उपेता बुद्धधम्मे हि 18 हि नायका 32 लक्षनुपेता सीतानुव्यञ्जनाधरा व्यामपभाय सुपभा सब्बे ते मुनिकुञ्जरा बुद्धा सब्बन्युतो एते सब्बे खीनासवाजिना महापभा महातेजा महापन्या महाबला महाकारुणिको धीरा सब्बे सानं सुखावहा दीपानाथा पतिष्ठाच तानालेनाच पानिनं गतिबंधु महेशासा शरणाच हितेशिनो सदैव कस्य लोकस्य सब्बे एते परायणा तेषाहं शिरसा पादे वन्दामि पुरुषोत्तमे वचसा मनसा चैव वन्दामि ते तथागते शयने असने ठाने गमने चापि सर्वदा सदा सुखेन रक्षन्तु बुद्धा सन्ति करातुवं ते वीतं अनुरक्षन्तु सन्तो मुक्तो सर्वभयैः सर्वरोगा विनिमुक्तो सर्वसन्तापवर्जितो सर्ववेरमतिकन्तो निवृत्तो चतुवं भव तेषां सच्चेन शीलेन खन्ति मेत्ताबलेन च तेऽपि तुम अनुरक्षन्तु आरोग्येन सुखेन च पुरस्थिमस्मिन् दिशा भागे सन्ति भूता महिद्धिका तेऽपि तुम अनुरक्षन्तु आरोग्येन सुखेन च दक्षिणस्मिन् दिशा भागे सन्ति देवा महिद्धिका तेऽपि तुमनुरक्षन्तु आरोग्येन सुखेन च पश्चिमस्मिन् दिशा भागे सन्ति नागा महिद्धिका तेऽपि तुमनुरक्षन्तु आरोग्येन सुखेन च उत्तरस्मिन् दिशा भागे सन्ति यक्षा महिद्धिका तेऽपि तुमनुरक्षन्तु आरोग्येन सुखेन च पुरस्थिमेन धतरट्ठो दक्षिणेन विरुल्लको पश्चिमेन विरूपको कुबेरो उत्तरं दिशं चत्तारो ते महाराजा लोकपालाय शशिनो तेऽपि तुमनुरक्षन्तु आरोग्येन सुखेन च आकाशट्ठा च भूमट्ठा देवानागा महिद्धिका तेऽपि तुमनुरक्षन्तु आरोग्येन सुखेन च इद्धिमन्तो च ये देवा वसन्ता इदशासने तेऽपि तुमनुरक्षन्तु आरोग्येन सुखेन च सब्बित्यो विभजन्तु सब्बरोगो विनश्यतु माते भवत्वन्तरायो सुखी दीर्घायुको भव अभिवादनशीलिस्स नित्यं उद्धापचायिनो चत्तारो धम्मा वर्धन्ति आयुवन्नो सुखं बलं एतेन सच्चवज्रेन शोथिते हन्तु सर्वदा एतेन सच्चवज्रेन सर्वदुःख सर्वभय सर्वरोग विनश्यतु
एतेन सच्चवज्रेन होतु ते जयमङ्गलं ति बाहुं सहस्रमभिनिमितसायुधन्तं गिरिमेखलं उदितघोरससेनमारं दानादिधम्मविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि मारातिरेकमभियुज्झितसब्बरतिं घोरं पनालवकमखमथ दयखं खन्ति सुदन्तविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि नालागिरिगजवरं अतिमत्तभूतं धावग्गिचक्रमसनि वसुदारुणन्तं मेतम्बुसेकविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि उक्खितखड्गमतिहस्तसुदारुणन्तं धावन्ति योजनपथं गुलिमालवन्तं इद्धिभिशङ्खतमनो जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि कट्वानकट्ठमुदरं इव गाभिनीय चिंसाय दुष्टवचनं जनकाय मध्ये सन्तेन सोमविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि सच्चं विहाय मतिसच्चकवादकेतु वादाभिरोपितमनं अति अन्धभूतं पन्यापदीपजलितो जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि नन्दोपनन्दभुजगं विबुधं महिद्धि पुत्तेन थेरभुजगेन दमापयन्तो इद्दुपदेशविधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि दुग्गाहदिठिभुजगेन सुदट्टहत्तं ब्रह्मां विशुद्धिजुतिमिधिबकाभिधानं ज्ञानागदेन विधिना जित्वा मुनिन्दो तन्तेजसा भवतु ते जयमङ्गलानि एतापि बुद्धजयमङ्गल अट्ठगाथा यो वाचको दिनदिने सरते मतन्दी हितवाननेकविविधानि चुपद्दवानि मोक्षं सुखं अधिगमेय नरो सपन्योति एतेन सच्चवज्रेन सोथिते ह्वन्तु शब्दा एतेन सच्चवज्रेन सब्बदुःख सब्बभय सब्बरोग विनश्यतु एतेन सच्चवज्रेन होतु ते जयमङ्गलं ति पुनः सब्बे सत्ता सुखे ह्वन्तु सब्बे पाना सुखे ह्वन्तु सब्बे मनुष्य सुखे ह्वन्तु सब्बे अमनुष्य सुखे ह्वन्तु सब्बे देवा सुखे ह्वन्तु सब्बे आर्या सुखे ह्वन्तु सब्बे अनर्या सुखे ह्वन्तु सर्व प्राणी मात्र दुःखातून रोगातून संकटातून त्रासातून भयातून वेदनेतून मुक्त हो
सर्व प्राणीमात्रांना सुख शांती समाधान आयुष्य आरोग्य आणि बल प्राप्त हो. सर्व प्राणीमात्रांच्या इच्छा आकांक्षा ढगातून मुक्त झालेल्या चंद्रमाप्रमाणे पूर्णत्वास जाओ. सर्वांचं मंगल हो, सर्वांचं कल्याण हो, सर्वांचं भल हो. भवतु सब मंगलं, भवतु सब मंगलं, भवतु सब मंगलं. साधु साधु साधु. बुद्धं नमामि, धम्मं नमामि, संघं नमामि.